सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भक्तः कुलशेखरः हरिनारायणः केरलं। चेरराज्यस्य राजा कुलशेखरः अत्यन्तम् ईश्वरभक्तः। प्रतिदिनं हरिकथाश्रवणे तत्परः भवति स्म सः। हरिकथां श्रावयितुं सः कमपि पण्डितं स्वकीयप्रासादं प्रति आनाययति स्म। तस्मै पण्डिताय यथा योग्यम् उपायनम् अपि ददाति स्म। राज्ञः एतादृशी प्रवृत्तिः राज्यै न रोचते स्म। अमात्यः अपि राज्ञः विषये असन्तुष्टः आसीत्। तौ उभौ अपि मिलित्वा निश्चितवन्तौ यत् राज्ञः हरिकथाश्रवणे भग्नः करणीयः इति। एकदा रामायणसप्ताहः आरब्धः। अन्तिमे दिने राजा पण्डिताय अमूल्यानि रत्नानि दत्तवान्। तत्सर्वं स्वीकृत्य पण्डितः स्वगृहं गन्तुम् उद्यतः। तदवसरे कश्चन भटः आगत्य उक्तवान्, श्रीरामविग्रहस्थः अमूल्यः हारः न दृश्यते इति। एतत् श्रुत्वा सर्वे आश्चर्येण स्तब्धाः जाताः। रामविग्रहः यत्र स्यात् तं प्रकोष्ठं स्वयं राजा, अमात्यः, पण्डितः चेति त्रयः एव प्रविष्टवन्तः आसन्। अहं हारं न स्पृष्टवान् एव। भवन्तः मम देहस्य परिशोधनं कर्तुम् अर्हन्ति इति उच्चैः अवदत् अमात्यः। ततः भटाः तस्य देहस्य परिशोधनं कृतवन्तः, किन्तु तत्र किमपि न लब्धम्। राज्ञा वारितः अपि पण्डितः अवदत्, ममापि परिशोधनं कर्तुम् अर्हन्ति भवन्तः। राज्ञा दत्तेभ्यः आभरणेभ्यः ऋते मत्समीपे अन्यत् किमपि नास्ति इति। अमात्यः स्वयम् अग्रे आगत्य पण्डितस्य परिशोधनं कृतवान्। आश्चर्यं नाम तस्य स्यूते श्रीरामविग्रहस्थः हारः प्राप्तः। एतद्दृष्ट्वा सर्वे दिग्भ्रान्ताः जाताः। एतादृशस्य चौर्यस्य दण्डः कः इति मन्त्री गुरुम् अपृच्छत्। कालसर्पदंशः एव दातव्यः इति गुरुणा उक्तम्। एवं तर्हि कालसर्पः आनीयताम् इति आज्ञां कृतवान् अमात्यः। भटाः गत्वा कालसर्पं घटे निक्षिप्य आनीतवन्तः। ईश्वरो रक्षतु इति उक्त्वा पण्डितः घटे हस्तं निक्षेप्तुम् उद्युक्तः। किन्तु तावता राजा अग्रे आगत्य, भवान् मे अतिथिः, भवतः जीवनरक्षणं मम कर्तव्यम् इति उक्त्वा घटे स्वयं हस्तं प्रवेशितवान्। एतद्दृष्ट्वा सर्वे हाहाकारं कृतवन्तः। विस्मयः नाम राज्ञः करस्पर्शेन सर्पः स्वयं बहिः आगतवान्, न तु तं दष्टवान्। एतत् विलोक्य सर्वे विस्मिताः जाताः। राजा अपि स्वयं भगवतः कारुण्यं दृष्ट्वा विरक्तो भूत्वा राज्यभारं स्वपुत्राय दत्त्वा पण्डितेन साकं गतवान्। सः अनन्तरकाले भक्तः कुलशेखरः इति ख्यातः जातः।